इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्यवार्ताः। पंजाब उत्तरप्रदेशयोः विधानसभा निर्वाचनाय मतदान प्रक्रिया शान्तिपूर्णरीत्या प्रचलति। विदेशमन्त्री सुब्रह्मण्यम् जयशंकरः उक्तवान् यत् चीनदेशद्वारा सीमासन्देहे उल्लंघनानन्तरं भारतस्य चीनदेशेन सह सम्बन्धः कठिनतमायां स्थितौ अस्ति। एयर इंडिया इति वायुसेवया युक्रेन देशतः भारतीयान् जनान् निष्कासयितुं तिसृणां उड्डयनसेवानां संचालनस्य घोषणा कृता। देशे साम्प्रतं यावत् सप्तत्रिंशल्लक्षाधिक पञ्चसप्तत्यधिकैकशतकोटितोप्यधिकेभ्यः जनेभ्यः कोविडरोधि सूच्यौषधानि प्रदत्तानि। अपि च राष्ट्रपतिः रामनाथकोविन्दः श्वः विशाखापत्तनम् इति क्षेत्रे भारतीय नौसेनायाः व्यवस्थाजन्यसन्नद्धतायाः समीक्षां करिष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैवाचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। पंजाब उत्तरप्रदेशयोः विधानसभा निर्वाचनाय मतदान प्रक्रिया शान्तिपूर्णरीत्या प्रचलति। मध्याह्ने एकवादनं यावत् उत्तरप्रदेशे पञ्चत्रिंशत्, पंजाबे च चतुस्त्रिंशत् प्रतिशतं मतदानस्य सूचना आसीत्। अवधेयं वर्तते यत् उत्तरप्रदेशे तृतीयचरणस्य विधानसभा निर्वाचनं पंजाबे च सर्वेभ्यः सप्तदशाधिकैकशत आसनेभ्यः मतदानं समुचितरूपेण प्रचलन् अस्ति। मतदान प्रक्रिया सायं षड्वादनं यावत् प्रचलिष्यति। तत्रैव उत्तरप्रदेशे षोडश जनपदानां नवपञ्चाशद् विधानसभा क्षेत्रेष् मतदानानि प्रचलितानि। एतेष् क्षेत्रेष् हाथरस, एटा, मैनपुरी, फिरोजाबाद, फर्रुखाबाद, कन्नौज, इटावा, औरैया, कानपुर ग्रामीण, कानपुर नगर, झांसी, ललितपुरम च सम्मिलिताः सन्ति। एतस्य तृतीय चरणस्य मतदानाय सप्तविंशत्यधिक षट्शतं प्रत्याशिनः एतेषु क्षेत्रेषु सन्ति। एतदनन्तरं पंजाबे सर्वेभ्यः सप्तदशाधिकैकशत आसनेभ्यः चतुरधिक त्रिशतोत्तरैकसहस्रं प्रत्याशिनः स्वभाग्यं परीक्षन्ते। विदेशमन्त्री डॉ सुब्रह्मण्यम् जयशंकरः ह्यः म्यूनिख सुरक्षा सम्मेलनात् पृथक् यूरोपम् एशियां च समित्य विश्वस्य अन्यदेशानां मन्त्रिभिः साकम् उपवेशनम् अकरोत्। डॉ एस जयशंकरः रोमानिया, मंगोलिया, स्वीडन चेति देशानां विदेशमन्त्रिभिः साकं सहैव सम्मेलनं भागग्रहीतानां अन्यप्रतिनिधिभिः साकम् उपवेशनम् अकरोत्। अवसरेऽस्मिन् सः उक्तवान् यत् चीनदेशद्वारा सीमासन्धेः उल्लंघनानन्तरं भारतस्य चीनदेशेन सह सम्बन्धः कठिनतमायां स्थितौ अस्ति इति। टाटा समूहस्य विमानसेवया एयर इंडिया इत्यनेन अस्मिन् मासे भारत युक्रेनयोर्मध्ये तिसृणाम् उड्डयनसेवायाः संचालनस्य घोषणा कृता अस्ति। एयर इंडिया इत्यनेन उक्तं यत् भारत युक्रेनयोर्मध्ये फरवरी मासस्य द्वाविंशतिः, चतुर्विंशतिः, षड्विंशतितमेष् दिनांकेष् तिस्रः उड्डयनसेवाः संचालयिष्यन्ते। इतः पूर्वं युक्रेन रूसयोर्मध्ये वर्धमानाम् असामान्यां स्थितिम् आलक्ष्य युक्रेनस्थेन भारतीय दूतावासेन उक्तं यत् विद्यार्थिनः सन्त्रस्ततां नानुभवेयुः। दूतावासेन सारल्येन उपलब्धाभिः उड्डयन सेवाभिः प्रत्यागमनस्य परामर्शो जनेभ्यः दत्तः। दूतावासेन एतदपि उक्तमस्ति यत् आगामिष् दिवसेष् अपि एयर इंडिया इति वायुयानसेवया युक्रेनदेशस्य अन्ताराष्ट्रियो विमानन उद्योगेन च अतिरिक्तानि उड्डयनानि संचालयिष्यन्ते। प्रियाः
श्रोतारः संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। देशे साम्प्रतं यावत् सप्तत्रिंशल्लक्षोत्तर पञ्चसप्तत्यधिकैकशतकोटितोप्यधिकेभ्यः जनेभ्यः कोविडरोधी सूच्यौषधानि प्रदत्तानि। स्वास्थ्यमन्त्रालयेन संसूचितं यत् ह्यः एकाशीतिसहस्राधिक त्रिंशत्लक्षजनाः सूच्यौषधम् अधिगतवन्तः। तत्रैव स्वस्थता प्रतिशतता अधुना समभिवर्ध्य 98.28% अंकिता। विगते अहोरात्रे भूयोऽपि 48,000 जनाः आरोग्यं प्राप्तवन्तः, अपि च 19,000 जनेषु संक्रमणस्य पुष्टिः जाता। पूर्वी नौसेना कमान इति नियन्त्रण समूहस्य श्वः राष्ट्रपतिः विशाखापत्तनम् इति क्षेत्रे भारतीय नौसेनायाः फ्लीट रिव्यू इति वार्षिक कार्यक्रमे व्यवस्थाजन्य सन्नद्धतायाः समीक्षां करिष्यति। तदर्थं च सर्वविध सज्जता संजाता अस्ति। फ्लीट रिव्यू इति आयोजने 60+ जलयानानि 55 संख्यायां पनडुब्बी इत्याख्यानि जलान्तिकयानानि नैकानि विमानानि च सम्मिलितानि भविष्यन्ति। अयं 12वां फ्लीट रिव्यू इति कार्यक्रमः अस्ति। देशस्य स्वतन्त्रतायाः 75वां वर्षावसरे आयोज्यमानस्य अस्य आयोजनस्य वैशिष्ट्यमपि अस्ति। प्रधानमन्त्री नरेन्द्रमोदी श्वः शिक्षा कौशलयोः वेबिनारम् अन्तर्जालीय कार्यशालायाः पूर्णसत्रं सम्बोधयिष्यति। शिक्षा मन्त्रालयः अस्य वर्षस्य केन्द्रीय आयव्यय प्रपत्रस्य घोषणानन्तरम् अस्याः विचारमन्थन कार्यशालायाः आयोजनं विधास्यति। अस्याः अन्तर्जालीयायाः कार्यशालायाः उद्देश्यं जनानां शिक्षा उद्योगक्षेत्रयोः विशेषज्ञैः साकं विचारमन्थनमस्ति। अस्माकं वार्ताहरः विज्ञापितवान् यत् सर्वकारः अस्य वर्षस्य आयव्यय प्रपत्रं सुदृढीकर्तुं महत्वपूर्णक्षेत्राणां सम्बन्धे अस्याः अन्तर्जालीय कार्यशालायाः श्रृंखलायाः आयोजनं कुर्वन् अस्ति। अद्य प्रधानमन्त्री नरेन्द्रमोदी मध्यप्रदेशस्य इन्दौरनगरे गोबर धन इत्यस्य बायो सीएनजी संयन्त्रस्य उद्घाटनम् अकरोत्। सः च दृश्यश्रव्यमाध्यमेन उद्घाटयन् उक्तवान् यत् स्वच्छाम् ऊर्जां प्रति सबलं जनानां नयनम् अस्माकम् उद्देश्यम् अस्ति। मध्यप्रदेशे 48वां खजुराहो नृत्यमहोत्सवम् अद्यारभ्य आमानयिष्यति। भारतीय शास्त्रीय नृत्यशैलीनां प्रस्तुतेः अयं लोकप्रिय कार्यक्रमः एकसप्ताहपर्यन्तं समनुष्ठास्यते। अस्य कार्यक्रमस्य समापनम् अस्य मासस्य 26वें दिनांके भविष्यति। महोत्सवस्य उद्घाटनं राज्यपालः मंगूभाई पटेलः अद्य सायंकाले करिष्यति। अस्मिन् महोत्सवे देशस्य विदेशस्य च प्रसिद्धाः कलाकाराः प्रस्तुतिं दास्यन्ति। वरिष्ठः भाजपादलनेता नरेन्द्रमोदी अद्य उत्तरप्रदेशस्य हरदोईनगरे राजनैतिकसभां सम्बोधितवान्। तत्र चतुर्थे चरणे विधानसभानिर्वाचनं भविष्यति। जनसभां सम्बोधयन् श्रीमोदी उक्तवान् यत् द्विगणितचालकशक्तियुतं प्रशासनं राज्यस्य उन्नत्यै विनैव भेदेन नैकविधानि विकासकार्याणि कृतवत्। सः विपक्षे वाचिकाक्रमणं कुर्वन् उक्तवान् यत् एते परिवारवादिनः सन्ति, एते केवलं स्वस्य परिवारस्य एव विकासे दत्तावधानाः सन्ति। सः अग्रे उक्तवान् यद् परिवारवादिनः सम्प्रति जातिवादी विषम बमन्तः परिभ्रमन्ति। एतादृशाः जनाः स्वकीयैव परिवारे स्थानादिग्रहणाय आसन्दाय वा युद्धरताः भवन्ति। सः च अन्ते उक्तवान् यद् द्विगुणितचालकशक्तियुतं भाजपा प्रशासनं निर्धनेभ्यः कृषकेभ्यः युवभ्यश्च कार्यं करोति। राष्ट्रपतिः उपराष्ट्रपतिः प्रधानमन्त्री च अरुणाचलप्रदेश मिजोरमयोः स्थापनादिवसे जनेभ्यः शुभकामनाः दत्तवन्तः। राष्ट्रपतिना समुदीरितं यत् प्राकृतिक सौन्दर्येण समृद्धं सांस्कृतिक परम्परया च विभूषिते एते राज्ये विविधतायाम् एकतायाः प्रतीके स्तः। उपराष्ट्रपतिः एम वेंकैया नायडुना स्वीये ट्वीट सन्देशे प्रोक्तं यत् अरुणाचलप्रदेशः स्वीयै प्राकृतिक सौन्दर्याय जैव विविधतायै च आतिथ्य सत्काराय अपि ज्ञायते।
भारत वेस्टइंडीज देशयो मध्ये 20-20 क्रिकेट श्रृंखलाया तृतीया अंतिमा च प्रतिस्पर्धा अद्य कोलकाताया ईडन गार्डन्स प्रांगणे आयोजयिष्यते। इति वार्ताः।